वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सर्वेभ्यः नमो नमः। मम नाम मनस्विनी मिश्र। अहं केन्द्रीय संस्कृत विश्वविद्यालये श्री सदाशिव परिसरे शिक्षाशास्त्री विभागे ख वर्गीय छात्रा अस्मि। मम अनुक्रमाङ्क 13+100। तत्र शिक्षाशास्त्री विभागे पञ्चपत्राणि सन्ति। तेषु पत्रेषु भाषाशिक्षा अन्यतमः। भाषाशिक्षा मध्ये प्रथम अन्वितिः भाषाविज्ञानस्य अर्थ, भाषाविज्ञानस्य अंगानि, भाषाविज्ञानस्य प्रासंगिकता विषये अहं चर्चा कुर्मः। आदौ जानीमः भाषाविज्ञानं नाम किम्। भाषायाः वैज्ञानिकम् अध्ययनं भवति भाषाविज्ञानं। विज्ञानं नाम विशिष्ट अध्ययनं। भाषाविज्ञानं भाषा आचरण विषये, भाषायाः स्वरूप विषये, भाषायाः परिवर्तनं च सम्यक् बोधयति। पूर्वे भाषाविज्ञान फिलोलॉजी नामे आसीत्। फिलोलॉजी शब्द फिलो लोजी इति शब्दस्य द्वये उत्पन्नः भवति। फिलो इत्युक्ते प्रीति, लोजी इत्युक्ते वार्ता। वार्तालापे प्रीति इति फिलोलॉजी इति उच्यते। तत्परं जानीमः भाषाविज्ञानस्य केचन परिभाषाः। भाषाविज्ञानस्य परिभाषाः भोलानाथ तिवारी महोदयानुसारं यस्मिन् विज्ञाने ऐतिहासिकदृष्ट्या तुलनात्मकदृष्ट्या च भाषायाः विविधसिद्धान्तानां निर्धारणं भवति तत् भाषाविज्ञानम् उच्यते। कर्णसिंह महोदयः वदति यत् भाषाविज्ञानं तादृशं विज्ञानं वर्तते यस्मिन् भाषायाः विभिन्नानि अंगानि स्वरूपाणि च निरूपयति भवन्ति। तत्परं जानीमः भाषाविज्ञानस्य अध्ययने किं लाभः वर्तते। प्रथमतः भाषाणाम् अपरिचितानां विषये सन्तुष्टिकरणं भवति। प्राचीन सांस्कृतिकं ज्ञानं भवति। मानवविकासस्य च प्रत्यक्षीकरणं भवति। मातृभाषायाः विविधरूपाणां स्पष्टज्ञानम् अवबोधने सारल्यं च। परस्परं विविधभाषासु अनुवादकार्यं भाषायन्त्राणां विकासे महत्त्वपूर्णं योगदानं। तत्परं जानीमः भाषायाः कानि अंगानि सन्ति। भाषायाः 4 अंगानि सन्ति। प्रथमतः ध्वनिविज्ञानं, द्वितीयतः रूपविज्ञानं, तृतीयतः वाक्यविज्ञानं, चतुर्थतः अर्थविज्ञानं। मानवभाषायाः अध्ययनस्य प्रमुखः विषयः ध्वनि विद्यते। सम्पूर्णा भाषा ध्वन्याश्रिता भवति। अत्रैव भाषाविज्ञान अपि ध्वनेः अध्ययनस्य महत्त्वपूर्णं स्थानं भवति। ध्वनिविज्ञाने मानवशरीरस्य उच्चारणम्, उपयोगिनाम् अवयवानां परिचयः क्रियते। तानि अंगानि सन्ति स्वरतन्त्रं, मुखं, जिह्वा, तालवादिकं च। ध्वनिविज्ञानस्य विषयाः सन्ति यथा उच्चारणयन्त्र, ध्वनीनां वर्गीकरणं, ध्वनिविकासरणं, तासां कारणानि, ध्वनिनियमार्थः। पदविज्ञानं नाम रूपविज्ञानं। निरूपयता आचार्य विश्वनाथेन अभिहितं वर्णाः पदं प्रयोगाय तत्त्वाधिकं कार्यबोधकाः इति। अस्मिन् पदविज्ञाने नामविधानां पदानाम् अध्ययनं क्रियते यथा संज्ञा, सर्वनाम, क्रियाविशेषणादीनां धातुरूपाणां शब्दरूपाणां वर्तते।
वाक्यनिर्माणस्य प्रक्रियायाः अध्ययनम् अत्र भवति। विश्वनाथस्य सुप्रसिद्धा परिभाषा वर्तते, वाक्यं स्यात् योग्यता आख्याङ्ख्या सन्ति युक्तः पदचयः। तत्परं जानीमः अर्थविज्ञानं। शब्दार्थयोः शब्दविदः अभेदसम्बन्धः स्वीकुर्वन्ति। सर्वे शब्दाः सार्थकाः भवन्ति। तत्परं जानीमः भाषाविज्ञानस्य प्रासङ्गिकता। शब्दानां परस्परं सम्बन्धः, तत् रूपाणां विकासः, देशकालयोः भेदानुसारम् उपयोगिता, अर्थसङ्कोचः, अर्थविस्तारः, पुस्तकानां निर्माणे उपयोगिता, उच्चारणज्ञानं महत्त्वपूर्णं, भाषाज्ञानस्य जिज्ञासायां बुद्धिः, नवीन उपकरणं, व्याकरणस्य व्याकरणम् इति भाषाविज्ञानस्य प्रासङ्गिकता वर्तते।